विज्ञापनमवधानेन श्रूयताम् अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमवतीर्णस्य श्रीमहालक्ष्मी गोदा समेतस्य श्री ज्वालोग्रगण्डभैरुण्ड योगानन्द लक्ष्मीनारसिंहस्वामिनः दिव्य परिपूर्णानुग्रहेण एतेषाम् भगवद्भक्तानाम् अखण्डायुरारोग्य सकलैश्वर्याभिवृद्ध्यर्थम् विश्वशान्त्यर्थम् लोककल्याणार्थम् सर्वसम्पत्समृद्ध्यर्थम् सङ्कल्पिता नवाह्निक एककुण्डात्मक वार्षिक ब्रह्मोत्सवाख्य कर्म कर्तुम् योग्यता सिद्धिरस्त्विति अनुगृह्णन्तु भवन्तः योग्यता सिद्धिरस्तु गृहीतः स्वासने उपविश्य मर्चो विहवेश्वस्तु भयम् द्वेन्द्रास्तनुवम् भुषेमास्मै प्रजयामातनोभिर्मारधामद्विषते सोमराजन्ने निर्मण्यम् प्रतिनुदन् पुरस्तादभ्यो गोपा परिपाहित् न्तु निगुतः पुनस्ते महिषान् चित्तम् प्रबुधा विनेशते तृणाम् भुवनस्य यस्पतिर्देव सुवितारमधिनातिशाहो यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् महिषः शर्म यगोषदस्मिन् पुरुक्षो नः प्रजाये हर्यश्वमृडयेन्द्रमानो रीरिषो महापराधाः सपत्ना अपदे भवन्विन्द्राग्निभ्यामवबाधामहेतादित्या उपरिस्पृशम् मोग्रन्थेत्तारमधिराजमक्रन् वाञ्छमिन्द्रममुतो हवामहे योगोजिद्धनजिदस्वजिद्यः नन्नो यज्ञम् विहवेदुषस्वास्य कुर्मो हरिवो मेदिनम् त्वाम् देवीम् वाचमजनयन्द्रदेवास्ताप्तिस्वरूपाः पशवो वदन्ति मानो मन्त्रेशमोर्जम् दुहानाधेनुर्वागस्मानुपसुष्टुतैतो अयम् मुहूर्तस्य मुहूर्तोऽस्तु भादीनाम् गुरुम् पूर्वमिन्दिरागृहमेधिलो पाञ्चरात्र प्रवर्तारम् वन्दे नारायणम् प्रभुम् विश्वक्सेनम् दधातार्क्ष्यम् भरद्वाजम् कपिञ्जलम् वसिष्ठादिमुनीन् वन्दे पाञ्चरात्र प्रवर्तकान् श्याम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजौ नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये यद्विरदवक्त्राद्याः पारिषद्याः परश्वतौ निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये तदेव लग्नम् सुदिनम् तदेव ताराबलम् चन्द्रबलम् तदेव विद्याबलम् दैवबलम् तदेव लक्ष्मीपदे तेऽङ्घ्रियुगम् स्मरामि योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवायेतर्मधर्मवा सकलकल्याणभाजनम् यत्र जायते समजम् नित्यम् व्रजामि शरणम् हरिम् सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलो येषाम् हृदिस्थो भगवान् मङ्गलाय तनो हरिस्तेषाम् जयस्तेषाम् कुतस्तेषाम् पराभवः येषामिन्द्रीवरस्यामोर्दयस्थो जनार्दनः धामहर्तारौ दातारौ सर्वसम्पदा रामम् श्रीरामम् भूयो भूयो नमाम्यहम् श्रीलक्ष्मीनारायणाभ्याम् नमः श्रीसीतारामाभ्याम् नमः श्रीमहालक्ष्मी गोदा समेतस्य श्री नृसिंह परब्रह्मणे नमः श्रीमदनन्दगरुड विश्वक्सेनादिभक्तपरिवारेभ्यो नमः द्वारपालकेभ्यो नमः श्रीकेशवादि चतुर्विंशतिमूर्तिभ्यो नमः पराङ्कुश परकालयामुनयतिवराधि पूर्वाचार्येभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः नमस्कारम् कुर्यात् आचार्यः दर्भेश्वासेनो दर्भान् धारयमानः
पवित्रपाणिः प्राणानायम्या ॐ पृथिव्याः पृष्ठऋषिः श्रीकूर्मो देवता सुतलं छन्दः आसने विनियोगः दासनाय नमः परब्रह्म ऋषिः परमात्मा देवता दैवे गायत्री छन्दः प्राणायामे विनियोगः ओम शुभाभ्युदयार्थं च शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णागोदावरयोर्मध्यदेशे शोभनदेवालये श्रीयादाद्रिक्षेत्रे आस्थानमण्डपे समस्त देवता भगवद्भागवत आचार्य सन्निधौ अद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री प्रभवादिषष्टि संवत्सराणां मध्ये स्वस्ति श्री शोभकृत् नाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुनमासे शुक्लपक्षे अद्य प्रतिपद्यां शुभतिथौ वासरः इन्दुवासरे शुभवासरे शुभनक्षत्रे उत्तराभाद्रा नक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषविशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमविनय अवतीर्णस्य श्रीमहालक्ष्मी गोदा समेतस्य श्रीज्वालोग्रगण्डभैरण्ड योगानन्दलक्ष्मी नारसिंहस्वामिनः दिव्य परिपूर्ण अनुग्रहेण विश्वशान्त्यर्थं लोककल्याणार्थं सर्वसम्पत्समृद्ध्यं च संकल्पिता नवाह्निक एककुण्डात्मका वार्षिक ब्रह्मोत्सव कर्मणः पूर्वाङ्गौ स्वस्तिवाचन पूर्वक रक्षाबन्धन महोत्सव कर्म करिष्यमाणः तदादौ द्रव्यशुद्ध्यर्थं वासुदेव पुण्याहवाचनं करिष्ये तदंग निर्विघ्नेन परिसमाप्त्यर्थं श्री विश्वक्सेन आराधनं करिष्ये एतत् कर्म श्रीपाञ्चरात्र शास्त्र दिव्यागमोक्त प्रकारेण सम्भावितनयनेन सम्भावितद्रव्येण यथा ज्ञानः करिष्यमाणानुग्रहात् करिष्यमाणः कुण्डमण्डप यागोपकरणादि समस्त द्रव्य शुद्ध्यर्थं च वासुदेव पुण्याहवाचनं करिष्ये तदंग निर्विघ्नेन परिसमाप्त्यर्थं श्री विश्वक्सेन आराधनं च करिष्ये तदंग पात्रासादनं च करिष्ये ओम शन्नो देवेरभिष्टाय आपो भवन्तु पीडये श्रीर्घ्यरूपिण्ये नमः ओम गंगायै पितृप्रियकराय पाद्यरूपिण्ये नमः इति पाद्यम् ओम सरस्वत्यै अमृतरूपिण्ये आचमनीयात्मन्ये नमः इत्याचमनी ओम वरुणाय स्नानीयात्मन्ये नमः इति स्नानीयम् ओम शान्त्यै शुद्धोदकरूपिण्ये नमः इति शुद्धोदकं परिकल्पयामि वैकुण्ठात् विरजानद्यै नमः आगच्छागच्छेति विरजानदीमावाह्या अष्टाक्षरिया सप्तवारमभिमन्त्रया अर्घ्यादिपात्रेषु जलं निक्षिप्य शेषजलेन अस्त्रमन्त्रेण पूजापकरणानि प्रोक्षयेत् ओम तुम्हो घंटायै नमः ओम धूम धूमागिराय नमः धूमपात्र ओम रं जगज्योतिरूपाय नमः सदीपं दीपपात्रं च भावाख्या धूपदीपै अभ्यर्चयेत् ओम धूपमाघ्रापयामि दीपं सन्दर्शयामि
गजास्वमुखसेवितः प्रसंसवदनश्रान्तप्रभाकरसमप्रभा नेत्रबाणरसेकेश विश्वरक्षापरायणः भक्तान्तराय विध्वंसे आर्यामार्त्यः कृपानिधिः विश्वक्सेनं चतुर्बाहु शङ्खचक्रगदाधरौ आसेनन्तर्जने हस्तम् विश्वक्सेनन्तमाश्रये समुचीनान्यवेत्परितो वदन्ति विश्वक्सेनान्नयन्ति योऽस्मान् द्वेष्टयम् च वयम् विस्मा विश्वक्सेनाभिवृषदाहवे तत्पुरुषाय विद्महे वेत्रहस्ताय धीमहि शान्तप्रचोदयात् ॐ भूर्भुवः विश्वक्सेनमावाहयामि ॐ भुवः विश्वक्सेनमावाहयामि ॐ सुवः विश्वक्सेनमावाहयामि ॐ भूर्भुवः स्वः विश्वक्सेनमावाहयामि परिवाराय श्रीमते विश्वक्सेनाय नमः स्वागता प्रतिमा स्थापना अभिमुखीकरणमुद्रा प्रदर्श्य हृदयाय नमः ॐ हृदसे स्वाहा ॐ सुखायै ॐ कवचाय ॐ ह्रौं नेत्राभ्यामस्त्राय भट विश्वक्सेनमुद्रां प्रदर्श्य परिवाराय श्रीमते विश्वक्सेनाय नमः तयोः अर्घ्यं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः तयोः पाद्यौ समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः आचमनीयौ समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः औपचारिकेन स्नानो ॐ नाभोहिष्ठामयो भुवस्थानवोर्जे दधातनाय चक्षसे योऽवश्यवनभारतस्तस्य भाजयते हनः मातरः अस्मारङ्गमामभोजस्य क्षयाय जन्मथा जनयथा जनः सपरिवाराय श्रीमते विश्वक्सेनाय नमः अनन्तरं शुद्ध आचमनीयं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः अक्षतान् समर्पयामि पाराय श्रीमते विश्वक्सेनाय नमः पुण्ड्रान् धारयामि नारायणाय विद्महे वासुदेवाय धीमहि विष्णुप्रचोदयात् परिवाराय श्रीमते विश्वक्सेनाय नमः वेदार्थमक्षतान् समर्पयामि यज्ञोपवेदम् परमम् पवित्रम् प्रजापतेर्यत्सहजम् पुरस्तात् स्वमग्र्यप्रतिमल्यशुद्धौ यज्ञोपवेदम् बलमस्तु तेजः परिवाराय श्रीमते विश्वक्सेनाय नमः श्रीचन्दनौ समर्पयामि गन्धद्वारान्दुराभरजाम् नित्यपुष्टाङ्गरीश्वरीं सर्वभूतानां दामिह बह्वये श्रियो परिवाराय श्रीमते विश्वक्सेनाय नमः चूर्णं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः पूजयामि ॐ श्रीमते नमः सूत्रवत्या समेताय नमः ॐ सेनेशाय नमः सर्वपालकाय नमः ॐ शोभनाङ्गाय नमः ॐ मणिकुण्डलधराय नमः ॐ दत्तकाञ्चनभूषणाय नमः हरिभद्राय नमः ॐ हरिप्रियाय नमः सर्वशास्त्रार्थतत्त्वज्ञाय नमः ॐ सर्वाभीष्टफलप्रदाय नमः परिवाराय श्रीमते विश्वक्सेनाय नमः नानाविधपरिमलपत्रकुसुमाञ्जलिम् समर्पयामि धूपमाघ्रापयामि ऊर्ध्वानन्दवारतिम् पृथिव्या वैश्वानरमृदाय जातमग्न्यो सम्राजपतिभिञ्जलानामासन्नापात्रम् जनयन्त देवा दीपम् दर्शयामि दीप्यस्वराजवेदो बद्धल्निर्दुम् मम पशोभश्च मह्यमावह जीवनम् च दिशो दिशाय श्रीमते विश्वक्सेनाय नमः धूपदीपानन्तरम् शुद्धाचमनीयम् समर्पयामि भागशः तत्र आसादित काश्मीरफलोपहार नैवेद्यो समर्पयामि प्रोक्ष्मैशिच्या शोषणदाहन प्लावनादिभिर्विरोध्य सुरभुषमत्रया मृतीकृत्य ॐ त्रया निवेद्य ॐ देवस्य त्वाजविदप्रभवेश्वरो बाहुभ्याम् पुरुषोऽस्ताभ्याम् मध्ये
मध्ये पानीयं समर्पयामि उत्तराभूषणं समर्पयामि प्रक्षालयामि ताम्बूलं समर्पयामि मन्त्रपुष्पदक्षिणां समर्पयामि नतो देवा वन्दना यथा विष्णुर्विचक्रमे सप्तधामभिः दक्षिणाकं ताम्बूलं समर्पयामि ओम नानाहिगोधे जातवेदोगामश्वं जगते अभिभ्रदग्धाय श्रिया बांबरेकातया गोविंदा गोविंदा अनया ध्यान आवाहनादि षोडशोपचार पूजया आवाहित श्री विश्वक्सेन सुप्रेत सुप्रसन्ना वरदो भवतु उत्तरे कर्मण्यविघ्नमस्तु भवन्तु महान्तो न गृह्णन्तु उत्तरेर्वकर्मण्य विघ्नमस्तु विश्वक्सेनं यथा स्थानमुद्वासयामि ओम यज्ञेन यज्ञेन देवाः तानि धर्माणि प्रथमायासन्ने देहनागो महिमानः सजन्ते यत्र पूर्वेदाध्यासन्ति देवाः शोभनार्थे क्षेमाय पुनरागमनाय च विश्वक्सेन प्रसादं भगवत्पादमूले समर्प्य भवदिशुराय पुरुषः शरेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठते प्रसाद सिद्धिरस्तु ओम भूमिर्भूम्नेति भूमौ सम्प्रोक्ष्य ओम भूमिर्भूम्नाद्योर्वरेणान्तरिक्षं महित्वा उदे देव्यदितेऽग्निमल्लादमल्लाध्यायादथे धनुर्धरायेति भूमौ सम्प्रार्थ्य ओम धनुर्धरायै विद्महे सर्वसिद्धेति धीमहि तन्नो धरा प्रचोदयात् द्वारेति गोमयेन निलिप्य ओम गन्धद्वारां दुराधरशान् नित्यपुष्टाङ्गरीशलीम् ईश्वरीं सर्वभूतानां तामिहो बह्वये श्रिया आपवन्दन्ति पञ्चचूर्णैरलङ्कृत्य ओम आपवन्दन्तु देवसे दीर्घायुत्वाय वर्तसे यस्तानुगाकीरिणामन्यमानो मर्त्यं मर्त्यो जोहवीमि सुवासैरि वस्त्रं लिधाय ओम युवासुवासा परवीदावात्सौ श्रेयान् भवति जायमानः कवयोन्नयन्ति स्वाधियो मनसा देवयन्तः ग्रीष्मो हेमन्तमन्त्रेण शालितण्डुलान् निक्षिप्य ओम ग्रीष्मो हेमन्तवतनो वसन्तः शरद्वर्षा सुभितन्नोऽसु तेषा मृगोनागो सदशारदानान् निवातयेषामभये स्यामा मध्ये अष्टदलपद्मं लिखित्वा ओम राकारविन्द्र कवितारविन्द्रो हवे हवे स्वाभगोषो रविन्द्रो हुवेन शक्रं पुरुहूतमिन्द्रज्ञ स्वस्ति नामभवाधात्विन्द्रः धन्वनागेति मन्त्रेण प्रागुदग्रान् दर्भालास्तीर्य ओम धन्वनागा धन्वनादित्ययेम धन्वना देव्रा समुदोदयेम धनधरशरोरवगानं गृह्णाति धन्वना सर्वा प्रतिशोदयेम कलशेष्विति मन्त्रेण सलक्षणं कलशं निक्षिप्य ओम कलशे सुधावति पवित्रे परिषच्यते उक्थैर्यज्ञेषु वर्धते देवीरिति गन्धोदकं पूरयित्वा ओम शन्नो देवीरभिष्टायापो भवन्तु वेदये शय्योरभिस्रावन्तु नः आपो वा इत्यभिमन्त्र्या ओम आपो वा इदं सर्वं विश्वभूतान्यापः प्राणावापः नवापो प्रथमापः सम्राडापो विराडापः स्वराडापश्चन्दागस्यापो ज्योतिर्गस्यापो यशोगस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्सुवापो देवस्यत्वेति मन्त्रेण ऊर्ध्वाग्रौ कूर्चं निक्षिप्य ओम देवस्य द्वादशप्रथमेश्विनार्बाहुभ्यां भूष्णोहस्ताभ्यामाददे प्रभो यज्ञेश्विति च्युतवल्लवान् निक्षिप्य ओम प्रभो यज्ञेषु देवयन्तो अर्चन्त्यावानवाभिपृथिवे षड्भे येषां ब्रह्माण्यसामानि विप्रा विश्वग्नयन्ति वनीनोनि शाखा फलनीरिति नारिकेल फलं विन्यस्य ओम या फलनीर्या
फला पुष्पायाश्च पुष्पिणे बृहस्पति प्रसूतास्तानो मन्थन्द्वमोहसः तस्मिन् कुम्भस्थजलौ शोषयामि दाहयामि शोषयामि दाहयामि प्लावयामि सुरभ्ये नमः ओम ब्रह्ममाधारशक्त्यै नमः ओम भूर्भुवस्सुवाहाय नमः ओम भावनन्दाय नमः ओम धनधरण्ये नमः ओम धनधर्माय नमः ओम ज्ञानाय नमः ओम वैराग्याय नमः ओम ऐश्वर्याय नमः ओम भद्रमाय नमः ओम ज्ञानाय नमः ओम वैराग्याय नमः ओम मनेश्वर्याय नमः ओम भूषाय नमः ओम ऋग्वेदाय नमः ओम यजुर्वेदाय नमः ओम सामवेदाय नमः ओम ब्रह्मवेदाय नमः ओम भौतिकाहंकाराय नमः ओम योगेशाहंकाराय नमः ओम वैकारिकाहंकाराय नमः ओम संसर्गुणाय नमः ओम ब्रह्मजोगुणाय नमः ओम दमदमोगुणाय नमः ओम महेतो यदेवादव्योमादुनयं भूपमः ओम महारूपाय नमः ओम ब्राह्मण्यमण्डलाय नमः ओम सोममण्डलाय नमः ओम सूर्यमण्डलाय नमः ओम ब्रह्मपद्माय नमः योगपीठं परिकल्प्य योगपीठाधिदेवताभ्यो नमः गन्धं समर्पयामि पुष्पाणि समर्पयामि धूपमाघ्रापयामि दीपौ सन्दर्शयामि तस्मिन् ओम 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 प्रवधानावस्थितः तदनुग्रहकाम्यः उज्जलावतार महाभिमदमन्त्रसिद्धिदा मन्त्रशरीर ओम नमो नमः ओम ब्रह्म सहस्रारं फट् भगवन् सुदर्शन आगच्छ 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 स्वाहा प्रणाम सपरिवाराय श्रीमते सुदर्शनाय ओम ज्ञानाय नमः उत्तरकलशे ओम धर्माय नमः प्रणाम स्वागत प्रतिमा स्थापना अभिमुखीकरणपरामृदर्श्य ओम चक्राय स्वाहा ओम विचक्राय स्वाहा ओम सुचक्राय स्वाहा ओम सूर्यचक्राय स्वाहा ओम ज्वालाचक्राय स्वाहा ओम श्री महासुदर्शनचक्राय स्वाहा अस्त्रशङ्खा चक्र गदा वनबालमुद्रां प्रदर्श्य प्रत्येकचक्रमुद्रां दर्शयेत् ध्यानो चक्रं कुल्तं कृपालं परशुरामशे गङ्गोदण्डपादो हलमुसलगदावज्रशूलांष्टहेरेण सव्यापसव्यैर्दधदकुलबलस्तम्भिदारातिदर्पैः हस्तेजोऽभिमाने नरकविजयिनो जृम्भतां सम्पदेव सपरिवाराय श्रीमते सुदर्शनाय नमः तयोः अर्घ्यं समर्पयामि सपरिवाराय श्रीमते सुदर्शनाय नमः तयोः पाद्यं समर्पयामि सपरिवाराय श्रीमते सुदर्शनाय नमः पानीयं समर्पयामि सपरिवाराय श्रीमते सुदर्शनाय नमः औपचारिकेन स्नानम् ॐ तच्छय्य रावणीमहे यज्ञाय यज्ञपदये स्वस्तिरस्तु सर्वानसेभ्यः ऊर्ध्वन्दिगातु भेषजान्नास्तद्विपदे चतुष्पदे शान्तिः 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 परिवाराय श्रीमते सुदर्शनाय नमः अनन्तरं शुद्ध आचमनीयं समर्पयामि परिवाराय श्रीमते सुदर्शनाय नमः वस्त्रयज्ञं समर्पयामि वस्त्राणि बेवसावसाथे युवोरच्छिद्रामन्दवोः सर्गाः अवातिरतमनुतानि विश्वर्तेन मित्र करुणासचेथे परिवाराय श्रीमते सुदर्शनाय नमः ऊर्ध्वपुण्ड्रान् धारयामि परिवाराय श्रीमते सुदर्शनाय नमः परिवाराय श्रीमते सुदर्शनाय नमः श्रीचन्दनो समर्पयामि परिवारां दुराधर्षां नित्यपुष्टाङ्गरीषिणे ईश्वरीं सर्वभूतानां दामिह भगवते श्रिया परिवाराय श्रीमते सुदर्शनाय नमः चूर्णं समर्पयामि कुमार
विलेपनं समर्पयामि परिवाराय श्रीमते सुदर्शनाय नमः पुष्पमालिकां धारयामि आजने ते परायणे दूर्वारोहन्तु पुष्पिनी हृदाष्टपुण्डरीकाणि समुद्रस्य गृहायिमे पुष्पैः पूजयामि सपरिवाराय श्रीमते सुदर्शनाय नमः ओम सुदर्शनाय नमः ओम चक्रराजाय नमः ओम त्रिलोचनाय नमः ओम षट्कोणान्तර संवर्तिने नमः ओम सहस्राराय नमः ओम आचक्राय नमः ओम विचक्राय नमः ओम सुचक्राय नमः ओम सूर्यचक्राय नमः ओम ज्वालाचक्राय नमः ओम महासुदर्शनचक्राय नमः परिमलपत्र पुष्पान् समर्पयामि सुपरिमलधूपमाघ्रापयामि मूर्धानन्दविश्वानरहृदाय जातभग्न्यो सम्राजपतिफल्जनानामासन्नामात्रञ्जनयन् देवाः प्रत्यक्षदीपं दर्शयामि ॐ विद्येरस्वजातवेदो भग्नन्निरतिं मम भजोस्वरक्षमावः च दिशो दिशा धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि परिवाराय श्रीमते सुदर्शनाय नमः वाणिमी फलं निवेदयामि परिशिक्ष्य शोषणदाहन प्लावनादिभिर्विशोध्या क्षेत्रया प्रतिकृत्य देवस्य प्रसवेश्वरोर्बाहुभ्याम् भूषोहस्ताभ्यादते मध्ये मध्ये पानीयं समर्पयामि उत्तरापोषणं समर्पयामि प्रक्षालनं समर्पयामि प्रक्षालयामि ताम्बूलं समर्पयामि पूर्णमन्त्रपुष्पदक्षिणां समर्पयामि गर्भस्थौ हेमबीजं विभावसो पुण्यफलदमभस्यान्तिं प्रयच्छमे सपरिवाराय श्रीमते सुदर्शनाय नमः ॐ मानसिकोऽसेत्यादवेदो गामश्वं पुरुषं जगद अविभ्रदग्नाय श्रियामा परिपादया अनया ध्यान आवाहनादि षोडशोपचारपूजा आवाहिता श्री सुदर्शन प्रियता एवं धर्मज्ञान प्रियता कुम्भस्य चतुर्दक्ष चतुरमूर्तियान्विन्यस्य तेषां प्रागादिक्रमेण शिवा आपस्सन्विधि प्रतिवचनं शिवापस्सन्तु गन्धाः सुगन्धाः पान्विधि प्रतिवचनं सुगन्धाः पान्तु अक्षताः स्वस्त्यक्षताः पान्विधि प्रतिवचनं स्वस्त्यक्षताः पान्तु पुष्पाणि सुपुष्पाणि पान्विधि प्रतिवचनं सुपुष्पाणि पान्तु सौमनस्य वस्तु दक्षिणाः स्वस्ति दक्षिणाः पान्विधि प्रतिवचनं स्वस्ति दक्षिणा पान्तु ऐश्वर्यवस्तु बहुधेयं चास्तु गर्भाः स्वस्ति गर्भाः पान्विधि प्रतिवचनं स्वस्ति गर्भाः पान्तु पवित्रमस्तु प्रसीदन्तु भवन्तः भवत्पुरुणज्ञातपुण्यास्वादयिष्ये स्पृशन् गुरोः पुण्याहं वाचयेत् ॐ भगवतो वरेणां भगवतो वेरेण भगवतस्तेजसा भगवतकर्मणा भगवतं कर्म करिष्यामि ॐ भगवानेव स्वदीयां स्वरूपस्थे प्रवृत्ति स्वशेषदैकरसेन अनेनात्मना स्वार्थस्वकर्तृभावेन स्वकीयकल्याणतमान् एकगुण्डात्मक वार्षिक ब्रह्मोत्सव अङ्गत्वेन अखिल परिजन वर्षदा अर्पितम् स्वयमेव उपक्रमदे ॐ भगवान्
पवित्र ओम वासुदेव पवित्र तादु पवित्र ओम पुण्याहमस्ति प्रतिवचनम् नारायणाय विद्महे वासुदेव ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् एकपदे द्विपदे त्रिपदे चतुष्पदे पंचदशे हस्ते रेयाय विशदाय पदाय मनोरथे साधो प्रकृतिः परं ब्रह्मा ओम यः सर्वेश्वर सर्वदर्शे समृद्धर्वसे स्वाहाराधयन् अय्योरादिरहन्तः भगवान् दीर्घायुरस्तु शिवमानीयमस्तु अक्षतैरक्षतश्चास्तु शिवनसः सौमनस्यमस्तु भगवान् वासुदेव करोति ओम भगवान् वासुदेवो वर्धतात् संकर्षणो वर्धतात् ओम भगवान् प्रद्युम्नो वर्धतात् अनिरुद्धो वर्धतात् ओम भगवान् पुरुषो वर्धतात् सत्यो वर्धतात् ओम भगवान् अच्युतो वर्धतात् भगवान् अनन्तो वर्धतात् ओम भगवान् वासुदेव प्रीयतात् संकर्षण प्रियतात् ओम भगवान् प्रद्युम्न प्रीयतात् अनिरुद्ध प्रियतात् ओम भगवान् पुरुष प्रीयतात् सत्य प्रियतात् ओम भगवान् अच्युत प्रीयतात् अनन्त प्रियतात् ओम भगवान् वासुदेव शान्तिरस्तु संकर्षण ओम भगवान् प्रद्युम्न शान्तिरस्तु ओम भगवान् पुरुष शान्तिरस्तु ओम भगवान् अच्युत शान्तिरस्तु स्तु परो देवो वासुदेवोऽस्तु शुद्धये केशवच्च श्रीमन्नारायणस्तदा शुद्धये विष्णुरस्वाध्य शुद्धये मधुसूदनः त्रिविक्रमो वामनश्च श्रीधरस्तास्तु शुद्धये शुद्धये स्तुतिविद्मतिः दामोदरः शुद्धयेस्तु पद्मनाभोऽस्तु शुद्धये विहङ्गमस्तु शुद्धये मधुसूदनान् विद्यादिदेव कपिलो विश्वरूपोऽस्तु शुद्धये विहङ्गमस्तु क्रोडात्मा शुद्धये वडपालनः धर्मो वागीश्वरो देव एकार्णवशयस्तथा देव पूर्वपादानभागः नारसिंहोऽस्तु शुद्धये अमृताहरणश्चापि श्रीपतिश्चास्तु शुद्धये कान्तात्माराहदित्यास्तु कालनेस्तु शुद्धये पारिजातेस्तु भगवान् निक्रोध क्षेरस्तदा एकशृङ्गधरश्चास्तु वामनश्चास्तु शुद्धये त्रिविक्रमोदरश्चैव वामायधरस्तुभः वेदविद्यास्तु शुद्धये रामोधरधरश्चास्तु दुष्टश्चास्तु शुद्धये शुद्धयेस्तु सदा कल्कि सर्वदोषक्षयकरः शुद्धयेस्तु देव पादावशैलप्रभुः शुद्धये सन् सर्वेषात् शिवाय मुक्तिमूर्तिभ्याम् अविज्ञाय च कर्मणाम् भद्राणाम् स्थानानामपि सर्वदा वेदशास्त्रागमादेव प्रदानाविष्टसम्पदाम् मनोरोग्यमेधानाम् धनधान्यादिसम्पदाम् राज्याजनपदस्याभिवेदवानस्य मण्डलाम् पञ्चकालविशुद्धानाम् वैष्णवानाम् तपस्विनाम् सत्यमेवचास्तु शान्तिरस्तु पुनः पुनः अविघ्नमनिषच्चास्तु दीर्घरागिष्यमस्तु वै समाहितवरश्चास्तु सम्पदश्चोत्तरोत्तरम् वैष्णवाः भगवद्भक्ताः उत्सवाहितदेशः एकातिरो महात्मानः सर्वे भागवतोत्तमाः इति जपेयुः श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थम् लीलयावतीर्णस्य श्रीज्वालायोगानन्द लक्ष्मीनारसिंहस्वामिन् तत्कृपया लोककल्याणार्थम् सङ्कल्पितात् राजराष्ट्राभिवृद्ध्यर्थम् अखण्ड भारतावनि पुनर्व्यवस्थीकरण सुस्थिर सुपरिपालन अनुग्रह सिद्ध्यर्थम् यादाद्रिक्षेत्रे नवान्निक एकगुण्डात्मक वार्षिक ब्रह्मोत्सवाङ्गत्वेन पूर्वाङ्गभूतम्
శుద్ధి పుణ్యావాజనాకేన కర్మణ స్వస్తి భవంతో బ్రువంతు ఓం యత్పుణ్యన్నక్షత్రం యావత్ర సూర్యో దేవదేవోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య దేవదేవస్య జగత్కుటుంబినః జగద్రక్షణార్థం లీలయావతేరణస్య యాదాద్రినాథస్య పంచాత్మక స్వరూపస్య యాదృషితపోబలక్షేత్రస్య భక్తజన హృదయస్య ఆత్రత్రాణపరాజనస్య యాదాద్రినాథస్య నవాన్నిక ఏకగుండాత్మక వార్షిక బ్రహ్మోత్సవాంగత్వేన పూర్వాంగభూతం శుద్ధి పుణ్యావాజనాకేన కర్మణ స్వస్తి భవంతో బ్రువంతు స్వస్తి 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 ఇంద్రో వృద్ధశ్రవ శ్రీమద్భగవతో దేవదేవోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య దేవదేవస్య జగత్కుటుంబినః జగద్రక్షణార్థం లీలయావతేరణస్య శ్రీమన్నారాయణ చతుర్థావతార కృతే యాదాద్రినాథస్య శ్రీలక్ష్మీనారాయణస్య చతుర్థావతారస్య కలౌ యాదాద్రినాథస్య పంచభూతాత్మకస్య పంచబాలజనకస్య షట్చక్రరుదై సంబోధితస్య సప్తసాగరై సప్తకులపర్వతై సప్తద్వీపై సప్త ఋషి సేవ్యమానస్య సుఖపరాశర వేదవ్యాసాదిపై పరిభృతస్య అష్టలోకపాలకై అష్టదిగ్గజై అష్టవసుభై నవ బ్రహ్మభిర్ నవనాద సిద్ధ్యా విద్యాధరై ఆరాధ్యమానస్య యాదాద్రినాథస్య పంచాత్మక స్వరూపస్య యాదృషితపోబలక్షేత్రస్య భక్తజన హృదయస్య ఆత్రత్రాణపరాజనస్య ప్రహ్లాదక సంరక్షకస్య శ్రీలక్ష్మీ నృసింహస్వామిన్ తత్కృపయా లోక కళ్యాణార్థం విశ్వశాంత్యర్థం అఖండ భారతావని పునర్వ్యవస్థీకరణ సుస్థిర పాలన సుపరిపాలన అనుగ్రహ సిద్ధ్యర్థం యాదాద్రి క్షేత్రే నవాన్నిక ఏకగుండాత్మక వార్షిక బ్రహ్మోత్సవాంగత్వేన పూర్వాంగభూతం శుద్ధి పుణ్యావాజనాకేన కర్మణ వృద్ధిం భవంతో బ్రువంతు వృద్ధిర్నిరణ్యవర్ణాశ్చుదయప్పావకాయాసు జాతకస్యపో యాస్వింద్రో రాజావరుణో జాతిమధ్వే సత్యానృతే అవపశ్యంజనానాం దేవాదివి గృణ్వంతి భక్షయ్యా అంతరిక్షే బౌధా భవంతి చక్షుషా పశ్యదా పశ్యవయా తనవాపస్పృశ తత్వచం మే ఓమానస్సు వర్జన పవిత్రవదే శుక్రేణ దేవదేభ్యతే పవిత్రమర్చిషే పవిత్రేణ సవేన చ వైశ్వదేవీ పునదే దేవ్యాగాదే వైశ్వానరో రశ్మిభిర్మా పునాదు పునాహిమా
ब्रह्मणा इदं ब्रह्म मुनीमहे पावमानेरध्येते संभृतघोरसा भूतमस्तादे मादरिश्वना पावमानेर्यो अध्येते संभृतघोरसा स्मै सरस्वते दुहे रघो सर्पिर्मधुदग पावमाने स्वस्य देहे भाहि पयस्वते संभृतोरसः ब्राह्मणे स्मृतलोहिता पावमानेर्दिशल्दुनः इमं लोकमथो समर्थयन्तु नः देवे समाहुतः पावमाने स्वस्य देः भाहि धृतश्चलः ब्राह्मणे स्मृतलोहिता येन देवाः पवित्रेण आत्मानं पुरते सदा सहस्रधारेण पुनन्तुना प्राजापत्यौ पवित्रौ यागं निरन्वयौ येन ब्रह्मविदो वयौ पूरं ब्रह्म मुनेमहे सुनीते सह वा पुनादौ स्वस्य वर्णसमीच्य यमो राजा प्रबलाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु शुचेवो हव्यापरतः शुचे नागोधयोभ्यः सुरेभ्यः निश्चितिम् रतरवश्रुतिर्विद्धः शुचिः कवेः विलग्धे शुचयस्तव शुक्राभ्यानन्दयेरते ज्योतिगोष्यर्चयः भद्रार्णेभ्यमाशनयेन्द्रो बृहस्पतिः विष्णुरुक्रमः ब्रह्मणेस्तेवायोरेव प्रत्यक्षम् ब्रह्मारेव प्रत्यक्षम् ब्रह्म वदिष्यामि सत्यम् वदिष्यामि भक्तारमवतु अवतु वा भक्तारो भद्रम् कर्णेभिः शृणुयाम देवाः ब्रह्मसेवाक्षभिर्यजत्राभिः स्पष्टवागोसस्तनोभिः सेव देवहिरय्यदायुः इन्द्रो वृद्धश्रवाः पूषा विश्ववेदाः बृहस्पतिर्दधातु शान्ति शान्ति शान्तिः नमो ब्रह्मणे नमः स्वग्नये नमः पृथिव्ये नमः ओषधेभ्यः वाचे नमो वाचस्पतये नमो विष्णवे बृहदे करोमि शान्ति शान्ति शान्तिः नमो वाचे याचोदितायाचानदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमर्षिभ्यो मन्त्रवदेभ्यो मावामृषयो मन्त्रगतो मन्त्रवदयः पराधर्वाहमृषे मन्त्रगतो मन्त्रवतीन् पराधाम्वैश्वदेवे बालवत्यासगोस्वाम् जुष्टाम् देवेभ्यः ममे प्रदो सर्वपृथिवे धर्म विश्वमिदम् जगतु भूरम् वदिष्ये भुवनम् वदिष्ये वेदो वदिष्ये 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 तस्माहमिदमुपस्तरणम् मे तरणम् मे प्रजायै पशूनाम् भूजातुपस्तरणमहम् प्रजायै पशूनाम् भूयासम् पादौ प्राणापादौ मामा आशिष्टम् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदेन् देवेभ्यो वाचमुध्यासकम् मनुष्येभ्यस्तवा देवा वन्दशोभायै पितरो न वदन्तु शान्ति शान्ति शान्तिः भवन्तु रक्षकम् रात्रः परिधीगता यच्छदशमादित्यौ वेदना अन्तमा भव समरणेकादरस्वती देव्यमसन्दृशे प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठायाश्च स्मह्य प्रतिष्ठस्व तगुं विश्वदेव
परान्यो वादयत्रवः यततो वातते गृहे मृतस्य निद्र इन्द्रस्य गृहोऽसिदन्ध प्रपद्ये सगस्साश्व ओ प्रपद्ये देवहितं वरसात् शुक्रवच्चरद सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै सहना
भवतु सहनौ भुनक्तु तेजस्विनावधेतमस्तु मा विद्विषावहै ॐ दीप प्रज्वलनं कुर्यात् उत्तीप्यस्वजातवेदो भग्नं भजननिर्ममात् भजो शरवक्यमावह जीवनं च दिशो दिशो ज्योतिष्मतिं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि ज्योतिष्मतीं त्वा साधयामि ज्योतिष्कृतं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि भास्वतीं त्वा साधयामि ज्वलन्तीं त्वा साधयामि मल्मलाभवन्तीं त्वा साधयामि दीप्यमानां त्वा साधयामि रोचमानां त्वा साधयामि मृदस्रां त्वा साधयामि बृहद्योतिरं त्वा साधयामि बोधयन्तीं त्वा साधयामि जाग्रतीं त्वा साधयामि उद्वेप्यस्वजातवेदो भग्नं निरनिं मम पशोगुष्ठवक्यमावह जीवनं दिशो दिशा दीपराजाय नमः एते गन्धाक्षरपुष्पधूपदे पूत्तरयाभरणाद्यलङ्कारा सर्वोपचाराः सेपटु दीपान् ओम रं तेजसे पटु दीपान् प्रज्वाल्य उद्दीपवेदो मरुदे मम पशोगुष्यमावह जीवः जीवनं च ओ दिशा शुभो मुहूर्तो अस्तु दीपान् प्रज्वाल्य ओम उद्दीप्यस्वजातवेदो भग्नं निरनिं मम पशोगुष्ठवक्यमावह जीवनं च दिशो दिशा दीपान् प्रज्वालयामि दीपान् प्रज्वालयामि पृष्ठो विश्वाहोषधीराविवेश वैश्वानरः सहसा पृष्ठो अग्निस्सना दिवासरिषः पातु नक्तो ॐ दीपराजाय विद्महे स्वप्रकाशाय धीमहि तन्नाज्योतिः प्रचोदयात् साधकस्थान् दर्भान् गृहीत्वा अर्घोपिण्डस्य साक्षितमर्घ्यपात्रम् अतः कर्गजलम् अर्घजले सिञ्चन् कुम्भमुत्थाय प्रणवेन कुम्भमुत्थाय पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्यसमृद्धिरस्तु वेदसमृद्धिरस्तु आग्नेयामि पापं तत्प्रतिहतमस्तु सर्वसम्पदमस्तु सर्वशोभनमस्तु यादावृक्षेत्राभिवृद्धिरस्तु भक्ताभीष्टफलसिद्धिरस्तु ओम शतभारगो सहस्रधारम् अपरिमितभारमच्छिद्रमन्तरक्षय्य परमं पवित्रम् भगवान् वासुदेव पुनातु स्थानानिवेशादिसहस्रबाहोरयेभ्यः प्ररक्षयन्तौ ओम साक्ष्यां श्रीवासुदेवो मार्चयेतात् ओम दक्षिणायां संकर्षणामार्चयेतात् ओम प्रतीक्षां प्रत्युम्नामार्चयेतात् ओम दीक्षां मार्चयेतात् ओम ऊर्ध्वायां शिखराधरो महापुरुष मार्चयेतात् श्रीवैष्णवेभ्यः नानागोत्रेभ्यः नानानामेभ्यः वासुदेवः मन्त्रजपदक्षिणयजमानस्य मनसोत्साहपरिमितहिरण्यं तुभ्यमहं सम्प्रदये
पुण्याः वासनजलेन सर्वसंभारादीञ्च सम्प्रोक्ष्य ॐ येन देवाः पवित्रेण आत्मानं पुरदे सदा तेन सहस्रधारेण सदाद्यामगो हिरण्मयो तेन ब्रह्मविदो भयो भूतं ब्रह्म पुनेमहे इन्द्रस्य नेते सह मा पुनातु सोमस्वस्य वर्णः समेक्षा यमो राजा मूर्धयन्त्या पुनातु प्राणायाम्या पश्यपुत्र प्रजया योजेन एवं वेद श्रेष्ठानि श्रेष्ठानि द्रव्याणि द्रव्याणि देहि चित्तिं दक्षस्य सुभगत्वमस्मि सुभगत्वमिति सुभगत्वम् अस्मेत्यस्ते हव्यं समया समयाति अति याति यातीति याति ओम स्वस्ति विनय ओम अनाधृष्टावरस्तादग्नेराधे बच्च आयुर्मेदाः पुत्रवादे दक्षिणदगिन्द्रस्याधे पत्ये प्रजामेदाः सुषदापश्चाद्देवस्यास विदुराधे पत्ये चक्षुरमेधा आश्रोतिरुत्तरतो धातुराधे पत्ये रागस्पोषं मेदाः विधृतिरुपरिष्टात्र हस्पदेराधे पत्योजो मेधा विश्वाभ्योमानाष्ट्राभ्यस्पाहे मनोरश्वासे कश्यपस्यत्रिगायुषम् जपदग्ने स्त्रिगायुषम् यद्देवानान्त्रिगायुषम् तन्मे अस्तु त्रिगायुषम् येन धाता बृहस्पतिरिन्द्रस्य जायुषे पावतु तेन देववामि ब्रह्माणा जीवाता वे जीवानाय दीर्घायुत्वाय बलाय वर्चासे सुप्रजास्त्वाय जासा अथो जीव शरदः शतम् ॐ भवजतभानादसुञ्जोः अग्निस्त्रेणुत्रिधातोऽन्याक्षेदविदथा कपिः सत्रे घोरेकादशागो इहा यक्षच्च विप्रजच्छदा विप्रोधोतः परिष्कृतः न बन्धा बन्धके सभे इन्द्राविष्टो दृगम्भताश्चम्बरस्तनवपुरो नवदिन्दष्टधिष्टल् शतं वर्चुनः सहस्रम् ददाकतो अथो प्रत्युदरश्च वेदान् उत भाता विहितमन्नभेन दभेत्वा जहति पुत्रदेवाः अथा प्रवेत् पुत्रमिन्द्रो हरिश्चल् सखे विष्णो वितरम् विक्रमस्व रोचनो रोचभानः शोभनः शोभमानः कल्याणः प्रतिभागनादे निमः प्राते भागान्नादा धीमाः ओ श्रिये आयुर्विश्वम् विश्वमायुर्षे महि प्राजान्दाशाराधीनिधे यस्मै शातञ्जीवे मदातो वयन्ते चिक्रदत्स्वपाय भूवदग्ने व्याजस्वरो दासे उरुचे
युञ्जन्तु त्वा भरतो विश्ववेदसामन्नाय रवासा रातहोऽयम् दूरे चित्सन्तापरुषा स इन्द्रवाच्या वयन्तु सख्याय विप्रम् युद्धाक्षत्रीम् बृहते मर्कमस्मै सौत्रामन्यादधूषन्त देवाः अद्भुत्वा राजा वरुणाह्वयतु सोमस्त्वाह्वयतु पर्वारेभ्यः इन्द्रस्त्वाह्वयतु विद्याभ्यः शेनो भूत्वा विशापातेमाः शेनो हव्यन्नायत्वा परस्मादन्यक्षेत्रे अपारब्धम् चरन्तम् अश्विना पन्था गृणताम् सुगन्धा इमम् सा जाताभिसंवेशध्वम् ह्वयन्तु त्वा प्रतिजनाः प्रतिमित्रा वृषता इन्द्राग्ने विश्वे देवास्ते विषक्षेमामरिधरन् यस्ते हवम् विवदत्स जातो यश्च निष्ट्याः अपाञ्चमिन्द्रतम् कृत्वा देवमिह वागमया ஆனுடையான் அகதே கொண்டு வந்து தானே இன்னருள் செய்து என்னை முத்தவம் தானானான் மீனாய் ஆமையுமாய் நரசிங்கமாய் குரலாய் தானார் ஏனமுமாய் கற்கியாம் இன்னும் கார்வண்ணனே पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते आवहन् देवि तन्वाना वासागम् शिवभगावश्च अन्नपाने च सर्वदा ततो मे श्रियावः लोमसाम् बलभिः सह स्वाहा ब्रह्मचारिण स्वाहा शतमानम् भवति सदाय पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते तथास्तु तथास्तु हास्तु तथास्तु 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 शीघ्रमेव पुनर्दर्शन सुमंगली सिद्धिरस्तु शुभम आशिषस्तु यजमानस्य कामाः रोचमान शोभन शोभमान कल्याणः హలో వేదమే అర్చకులది వేరే మాది వేద పండితులది వేరే అంటే
హలో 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 చెయ్యి. హలో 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 పర్యంకాయ గరుడవాహనాయ వాసుదేవాయ నమః పీతవాససే సంకర్షణ ప్రత్యుమ్నా నిరుద్ధహయ శ్రీ శవరాహ నృసింహ వామన త్రివిక్రమ రామ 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 నమోస్తుతే అసుర దైత్య యక్ష రాక్షస భూత పిశాచ సిద్ధ యోగిని భాగిని బ్రహ్మ రాక్షస వినాయక పూతనా రేవతి స్కంద భూగమః అన్యాశ్చ మహాగ్రహాన్ హర హర దహర పదవద మధమద శబదవ పాదయ పాదయ ఆర్యారాధ్యాద గృహాణ గృహాణ ఆవిరావిర ధ్వంసయ ధ్వంసయ త్రాసయ త్రాసయ దుర్గ్య దుర్గ్య చక్రే నగయ వజ్రే వజ్రేయు సహస్రార హరాయ బాహు జయ జయ విజయ విజయ ఆనందాభాయ అప్రదేహ సహస్రవేద ప్రజ్వల ప్రజ్వల జ్వల జ్వల విశ్వరూపూతన మహాపురుష పద్మనాభవశీకరణ సర్వభూతవశీకరణ శంకర జగదాధర సర్వరాగ ప్రవర్తన సర్వలోకసారణ సర్వదేవ మహేశ్వర సర్వగ్రహ నివారణ సర్వయంత్ర ప్రభంజన సర్వదుఃఖ ప్రశమన సర్వద్వయ వినాశన సర్వబంధ విమోక్షణ సర్వదుస్వప్ననాశన సర్వభూతనమస్సుత సర్వభూతామేధన జనార్దన నమోస్తుతే. రక్షాసూత్రాధిదేవతాభ్యో నమః. వేదే గంధాక్షర పుష్పధూపదీపత్రయాభరణాద్యలంకారాः సర్వోపచారాः. అనుహవంబరి వాదంబరిక్షపౌ దుస్వప్నం దురితం తద్విషజ్యోతిషామ్యహం అనుహోతంబరిహోతగం జగనేర్యయసాకునౌ మృగస్య సురలక్ష్మ్యా తద్విషజ్యోతిషామ్యహం ఆరాతే అగ్నిరస్త్వారాత్మరసురస్తుతే నివారే త్వాభివర్షద స్వస్తిదే వనస్పతే స్వస్తి మే సువనస్పతే నమః కృత్సదే రుద్రాయ నమో రుద్రాయ చ కృత్సదే గోష్ఠమసి నమస్తే అస్తు మామాహింసి శివసి నమస్తే అస్తు మామాహింసి రుద్రాదేవ శకునే సామగాయ జ బ్రహ్మపుత్ర ఇవ సవనమసే స్వస్తి శకునే అస్తు ప్రతినస్తు మనా భవా మమాగ్నే వర్చో విహవే స్వస్తు వయం త్వేందా ప్రదిశశ్చతస్రస్త్వయాధ్యక్షేణ పృతనాజయేమ మమ దేవా విహవే సందు సర్వ ఇంద్రావందో మరుదో విష్ణురగ్నిః మమాంతరిక్షమురుగోతవస్తు పాతః పవతాత్ పాదే అస్మిన్ మయి దేవాద్రవిధమాయ జుల్హాత్ మయ్యాశీరస్తు మయి దేవహూతిః దేవ్యా హోతారావళిహల్నపూర్వ ఇష్టాస్య అద్యయ్యజంతు మమ యాని హవ్యాకోదిః సద్యా మనసో మే అస్తు. దేవీ షడుర్వీరురుణః కృణోత స్వే దేవాస ఇహ వీరయధ్వం.
अग्निर्मन्युम् प्रतिनुदन् पुरस्तादब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्चोयन्तु निगुतः पुनस्ते चित्तम् प्रबुधारितो धाता धातॄणाम् भुवनस्य यस्पदर्देव गोंसवितारमभिमातिशाहम् नो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् रव्यचा न महिषः शर्म यगोषधस्मिन् हवे पुरोहोतः पुरुक्षे हर्यश्वमृणयान् रपानारेरे सोमापरादाः हेन स्वपत्नापदो भवन्विभ्रामवबाधामहेतान् वसवो रुद्रादित्या उपरिस्पृश ओग्रम् वेत्तारमधिराजमक्रल्ल अर्वाञ्चमिन्द्रमुदो हवामहे गोजिह्वरविदस्वजित्यः इमन्नो यज्ञम् विहवेरिदस्वास्य गुरुम् हरिवो मेदिलम् त्वा विश्वरूपाः पशवो वदन्ति धेनुवाघस्मानुपसुष्ठुवैते नारायणो कामयद प्रजाः सृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसे देव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्ऋग्वेदशिरो योधीते ॐ अध नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एव भगो सर्वम् यद्भूतम् यच्च भव्यम् निष्कलङ्को निरञ्जनो निर्मलो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् एवं वेद